नमस्ते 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 पुरोगाणां चक्षुषे नमो दिवे नमः पृथिव्यै अक्षर प्राप्त प्रियमेधापो अक्षता अक्षपुत्रका पुत्रपुरन्नधुष्मत्तनः ओम नमाग्नेवत्तो देवे पुत्रो यमेधाना सर्वं सुषेमा मयि वेन पुतनाजेमा मम देवा विहवेशं पुनर्वयिन्द्रा बन्धो मरुतो विष्णुरग्निः भवान्तरिक्षमरुतो पवस्त्वमय्यं वातः कामे अस्मिन् वै देवः द्रविडमाय जन्तां मय्यास्मीरत्वमयि देवहूतिः दैव्याहोता रावणं प्रपूर्वेरिष्टामतनुवासुवीराः मह्यं जयन्तु मम यानि अव्यासो निःसत्यामनसो मे अस्तु तेनो मानिगां कथमज्जनाहं विश्वे देवासु अधिपुरुषकामे देवी ईश्वरर्वेरुणः विश्वे देवास इह वेदयत्वम् आत्महि प्रजया मातरो धर्मारधामत्सुसदेशो मराजन्म अग्निर्मन्यं प्रजनुदं पुरस्ताददत्तो गोपाः परिपाहि मस्मात् प्रत्यं चोयं च निगुतः पुनस्ते वैशां चित्तं प्रबुधा विनेशतु धाताधातृणां भवनस्ते मुदन्देवकं इमं यज्ञमस्मिनो भातृहस्तजन्देवास्मा श्रीयमानम् गुरुव्यता महिषत्कर्मयगुंसदस्महवे पुरोहोतं पुरुषो सह प्रजाये हरियत्समृदये प्रमाणो देवो मामराताः तेन सहस्रामते भवन्त्रिन्द्राजेभ्यामववासाम हेतान् वसवो रुद्रा आदित्यावपविष्टृशं पात्रं कर्तारभिराजमन्नं हरवान् समिन्द्रममसो हवामहे योगो निर्धनचिदग्रजित्याः हिमन्नो यज्ञं विहवे विषत्वाद्यमो हरिवो नेदिनस्वात् देवीं वाचमजनयं तदेवास्तां विश्वरूपाः पशवो भवन्ति दानो मम्प्रेषमोऽप्यं सुहानाभे मरुवागस्मात् सुधुगैको प्रापरणीव्याः फलाः पुष्पायाश्च पुष्पणीः अयं मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् आनुकूल्यताफलसिद्धिरस्तु आचम्या पवित्रो वा सर्वावस्थानां गतोऽपि वा यस्मरे नामभीजानां प्रभाष्याभ्यन्तरस्तुतिः पुण्डरीकाक्षाय नमः आचम्या ओहां वस्तुसहस्राय नमः ओहां मधोरोदयाय नमः ओहां वामदेवरुच्याय नमः ओहां मध्योयाय ओहां ईश्वराय नमः ओहां सदाशिवाय नमः प्रणवस्य ब्रह्मा ऋषिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओमापो ज्योतिरसोमृतं బ్రహ్మభూర్భువస్వరం అందరూ కూడా మమ అనుకోండి ఉపా కుదుర్దక్షయ ద్వారా శ్రీ పరమేశ్వర రామలింగేశ్వర స్వామి దేవతా సన్నిధౌ చాంద్రమానేన श्री शोभकृतनाम संवत्सरे उत्तरायणे शिशिर ऋतौ माघमासे कृष्णपक्षे द्वादश्यां गुरुवासरे शुभ नक्षत्रे शुभ योगे शुभकरण एवं गुण विशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः
श्रीमान् श्रीमतः पराशरसगोत्रोद्भवस्य नागलिंगम शर्मा नामधेयस्य धर्मभक्तिसमेतस्य सह कुटुम्बस्य कर्णुलगोत्रोद्भवस्य शरच्चन्द्रारेड्डी नामधेयस्य धर्मभक्तिसमेतस्य सह कुटुम्बस्य अडपालगोत्रोद्भवस्य मल्लारेड्डी नामधेयस्य धर्मभक्तिसमेतस्य सह कुटुम्बस्य श्रीपालगोत्रोद्भवस्य कृष्णा नामधेयस्य सह कुटुम्बस्य वेणुलगोत्रोद्भवस्य वंगेट बुच्चिरेड्डी नामधेयस्य धर्मभक्तिसमेतस्य सह कुटुम्बस्य पांडवल गोत्रोद्भवस्य वेंकटेश नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य अडपाल गोत्रोद्भवस्य वेंकटरेड्डी नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य कलिबल गोत्रोद्भवस्य श्रीनिवास नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य आदंडकाय गोत्रोद्भवस्य जंगय नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य अनर्ल गोत्रोद्भवस्य राघवेंद्र रेड्डी नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य पांडवल गोत्रोद्भवस्य रमेश नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य जरणिल गोत्रोद्भवस्य वर्षितलिंग नामधेयस्य धर्मद्रमस्य कृष्णुल गोत्रोद्भवस्य लक्ष्मणरेड्डी नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य कानकुल गोत्रोद्भवस्य नागराज नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य अडपाल गोत्रोद्भवस्य मुत्यमरेड्डी नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य अनगनल गोत्रोद्भवस्य सुधाकर रेड्डी नामधेयस्य धर्मद्रमस्य सहकुटुम्बस्य कौंडिन्य गोत्रोद्भवस्य